भगवते वासुदेवाय कृष्णं नारायणं वंदे कृष्णं वंदे व्रजप्रियं कृष्णं द्वैपायनं वंदे कृष्णं वंदे प्रथासुतं। नमो नमः। श्रीमद्भागवत महापुराणस्य अध्ययनार्थम् अस्मिन् उपक्रमे भवतां हार्दं स्वागतम्। गतपाठे वयम् एकपञ्चाशत्तमं द्विपञ्चाशत्तमं त्रिपञ्चाशत्तमं चतुःपञ्चाशत्तमं च श्लोकं पठितवन्तः। अस्मिन् पाठे पञ्चपञ्चाशत्तमं षट्पञ्चाशत्तमं सप्तपञ्चाशत्तमं अष्टपञ्चाशत्तमं च श्लोकं पठिष्यामः। नारद उवाच, अर्थात् देवर्षिः नारदः उक्तवान्, ज्ञानेनात्मनि पश्यामि सर्वमेतत्तवानघे, न विषादस्त्वया कार्यो हरिष्यन्ते करिष्यति। सूत उवाच, अर्थात् सूत महर्षिः उक्तवान्, क्षणमात्रेण तज्ज्ञात्वा वाक्यमूचे मुनीश्वरः। पदच्छेदः, ज्ञानेन आत्मनि पश्यामि सर्वं एतत् तव अनघे, न विषादः त्वया कार्यः हरिः शं ते करिष्यति। क्षणमात्रेण तत् ज्ञात्वा वाक्यम् ऊचे मुनीश्वरः। पदपरिचयः, भावार्थः च। ज्ञानेन इति अकारान्त नपुंसकलिङ्गस्य ज्ञान इति शब्दस्य तृतीया विभक्तेः एकवचनान्तं रूपं, ज्ञानदृष्ट्या इति भावः। आत्मनि इति नकारान्त पुंलिङ्गस्य आत्मन इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं, मनसि इति भावः। पश्यामि इति दृशिर् प्रेक्षणे इति परस्मैपदिनः धातोः कर्तरि लट्लकारस्य उत्तमपुरुषस्य एकवचनान्तं रूपम्, अवलोकयामि इति भावः। सर्वम् इति सर्वनाम्नः अकारान्त नपुंसकलिङ्गस्य सर्व इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं, सम्पूर्णम् इति भावः। एतत् इति सर्वनाम्नः दकारान्त नपुंसकलिङ्गस्य एतद् इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्, इदम् इति भावः। तव इति सर्वनाम्नः दकारान्त स्त्रीलिङ्गस्य युष्मद् इति शब्दस्य षष्ठी विभक्तेः एकवचनान्तं रूपं, भवत्याः इति भावः। अनघे इति आकारान्त स्त्रीलिङ्गस्य अनघा इति शब्दस्य संबोधन प्रथमा विभक्तेः एकवचनान्तं रूपं, हे निष्पापे इति भावः। विषादः इति अकारान्त पुंलिङ्गस्य विषाद इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्, अवसादः इति भावः। त्वया इति सर्वनाम्नः दकारान्त स्त्रीलिङ्गस्य युष्मद् इति शब्दस्य तृतीया विभक्तेः एकवचनान्तं रूपं, भवत्या इति भावः। कार्यः इति
अकारान्त पुंलिङ्गस्य कार्य इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं करणीयः इति भावः। हरिः इति इकारान्त पुंलिङ्गस्य हरि इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं भगवान् श्रीहरिः इति भावः। शम इति अव्ययम् कल्याणम् इति भावः। ते इति सर्वनाम्नः दकारान्त स्त्रीलिङ्गस्य युष्मद् इति शब्दस्य षष्ठी विभक्तेः एकवचनान्तं रूपं तव भक्त्याः इति भावः। करिष्यति इति डुक्रियकरणे इति परस्मैपदिनः धातोः कर्तरि लृट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपं करिष्यति इति भावः। क्षणमात्रेण इति अकारान्त नपुंसकलिङ्गस्य क्षणमात्र इति शब्दस्य तृतीया विभक्तेः एकवचनान्तं रूपं निमेषाभ्यन्तरे इति भावः। तत् इति सर्वनाम्नः दकारान्त नपुंसकलिङ्गस्य तद् इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं तत्कारणम् इति भावः। ज्ञात्वा इति कृदन्तम् अव्ययम् विज्ञाय इति भावः। वाक्यम् इति अकारान्त नपुंसकलिङ्गस्य वाक्य इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं वचनम् इति भावः। ऊचे इति ब्रूञि व्यक्तायां वाचि इति आत्मनेपदिनः धातोः कर्तरि लिट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् उक्तवान् इति भावः। मुनीश्वरः इति अकारान्त पुंलिङ्गस्य मुनीश्वर इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं देवर्षिः नारदः इति भावः। अन्वयः अनघे आत्मनि ज्ञानेन तव एतत् सर्वं पश्यामि, त्वया विषादः न कार्यः, हरिः ते शं करिष्यति। मुनीश्वरः क्षणमात्रेण तद् ज्ञात्वा वाक्यम् ऊचे। भावार्थः: हे निष्पापदेवी, अहं स्वस्य मनसि ज्ञानदृष्टिद्वारा तव सम्पूर्णस्य दुःखस्य कारणविषये विचारं करोमि। त्वया अवसादः न करणीयः, श्रीहरिः तव कल्याणं करिष्यति। देवर्षिः नारदः एकस्मिन्नेव क्षणे तस्य कारणं विज्ञाय उक्तवान्। भावार्थ: हे निष्पाप देवी, मैं अपने मन में ज्ञान दृष्टि के द्वारा तुम्हारे संपूर्ण दुख के कारण का विचार कर रहा हूँ। तुम्हें विषाद नहीं करना चाहिए, श्रीहरि तुम्हारा कल्याण करेंगे। देवर्षि नारद जी ने एक क्षण में ही उसका कारण जानकर कहा। नारद उवाच, अर्थात देवर्षि ही नारदः उक्तवान्। शृणुष्व वहिता बाले युगोयं दारुणः कलिः, तेन लुप्तः सदाचारो योगमार्गस्तपांसि च। जना अघासुरायन्ते शाठ्यदुष्कर्मकारिणः, इह संतो विषीदन्ति प्रहृष्यन्ति ह्यसाधवः। धत्ते धैर्यं तु यो धीमान् सधीरः पण्डितोऽथवा। पदच्छेदः: शृणुष्व
अवहिता बाले युगः अयम् दारुणः कलिः तेन लुप्तः सदाचारः योगमार्गः तपांसि च जनाः अघासुरायन्ते शाठ्यदुष्कर्मकारिणः इह सन्तः विषीदन्ति प्रहृष्यन्ति हि असाधवः धत्ते धैर्यं तु यः धीमान् सः धीरः पण्डितः अथवा पदपरिचयः भावार्थः च शृणुष्व इति सुश्रवणे इति आत्मनेपदिनः धातोः लोट्लकारस्य मध्यमपुरुषस्य एकवचनान्तं रूपं श्रवणं कुरु इति भावः अवहिता इति आकारान्त स्त्रीलिङ्गस्य अवहिता इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं सावधाना इति भावः बाले इति आकारान्त स्त्रीलिङ्गस्य बाला इति शब्दस्य संबोधन प्रथमा विभक्तेः एकवचनान्तं रूपं हे देवी इति भावः युगः इति अकारान्त पुंलिङ्गस्य युग इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं युगः इति भावः अयम् इति सर्वनाम्नः मकारान्त पुंलिङ्गस्य इदम् इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं एषः इति भावः दारुणः इति अकारान्त पुंलिङ्गस्य दारुण इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं भयङ्करः इति भावः कलिः इति इकारान्त पुंलिङ्गस्य कलि इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं कलियुगः इति भावः तेन इति सर्वनाम्नः दकारान्त नपुंसकलिङ्गस्य तद् इति शब्दस्य तृतीया विभक्तेः एकवचनान्तं रूपं तेन कारणेन इति भावः लुप्तः इति अकारान्त पुंलिङ्गस्य लुप्त इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं लोपङ्गतः इति भावः सदाचारः इति अकारान्त पुंलिङ्गस्य सदाचार इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं साधूनाम् आचरणम् इति भावः योगमार्गः इति अकारान्त पुंलिङ्गस्य योगमार्ग इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं योगस्य मार्गः इति भावः तपांसि इति सकारान्त नपुंसकलिङ्गस्य तपस् इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपं तपस्यादीनि इति भावः जनाः इति अकारान्त पुंलिङ्गस्य जन इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपं मनुष्याः इति भावः अघासुरायन्ते इति अघासुराय इति आत्मनेपदिनः नामधातोः कर्तरि लट्लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपम् अघासुराः इव आचरन्ति इति भावः शाठ्यदुष्कर्मकारिणः इति नकारान्तपुंलिङ्गस्य शाठ्यदुष्कर्मकारिन् इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपं षठताकर्मकर्तारः इति भावः इह इति अव्ययम् अस्मिन् समये इति भावः सन्तः इति तकारान्तपुंलिङ्गस्य सत् इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं
रूपम साधवः इति भावः। विषीदन्ति इति वि उपसर्गपूर्वकस्य सदृण विशरणगत्यवसादनेषु इति परस्मैपदिनः धातोः कर्तरी लट्लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपम् अवसादं प्राप्नुवन्ति इति भावः। प्रहृष्यन्ति इति प्रउपसर्गपूर्वकस्य हृषतुष्टौ इति परस्मैपदिनः धातोः कर्तरि लट्लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपं प्रसन्नाः भवन्ति इति भावः। असाधवः इति उकारान्तपुंलिङ्गस्य असाधु इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपं दुष्टाः जनाः इति भावः। धत्ते इति दुधाय धारणपोषणयोः इति आत्मनेपदिनः धातोः कर्तरी लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपं धारयति इति भावः। धैर्यम् इति अकारान्त नपुंसकलिङ्गस्य धैर्य इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं धीरताम् इति भावः। यः इति सर्वनाम्नः दकारान्त पुंलिङ्गस्य यद् इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं यः मनुष्यः इति भावः। धीमान् इति तकारान्त पुंलिङ्गस्य धीमत् इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं बुद्धिमान् इति भावः। पण्डितः इति अकारान्तपुंलिङ्गस्य पण्डित इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं विद्वान् इति भावः। अथवा इति अव्ययम् उत इति भावः। अन्वयः बाले अवहिता शृणुष्व अयं युगः दारुणः कलिः तेन सदाचारः लुप्तः योगमार्गः लुप्तः तपांसि च लुप्तानि शाठ्यदुष्कर्मकारिणः जनाः अघासुरायन्ते इह सन्तः विषीदन्ति असाधवः प्रहृष्यन्ति। यः धीमान् धैर्यं धत्ते सः धीरः अथवा पण्डितः। भावार्थः हे देवि भवती सावधानतया शृणोतु एषः भयङ्करः कलियुगः अस्ति एतेन एव कारणेन अस्मिन् समये सदाचारः योगमार्गः तपांसि च एतानि सर्वाणि लुप्तानि जातानि। अस्मिन् समये षठताकर्मकारिणः दुष्कर्मकारिणः च जनाः अघासुराः जाताः सन्ति। अस्मिन् समये सज्जनाः पुरुषाः कष्टस्य अनुभवं कुर्वन्ति अपि च दुष्टाः सुखिनः सन्ति। अस्मिन् कलिकाले यः बुद्धिमान् पुरुषः धैर्यं धारयति सः एव ज्ञानी अथवा पण्डितः अस्ति। भावार्थ हे देवी आप सावधानी से सुने यह भयंकर कलियुग है इसी के कारण इस समय सदाचार योग मार्ग और तप ये सबके सब लुप्त हो गए हैं। इस समय षठता कर्म करने वाले तथा दुष्कर्म करने वाले अघासुर बन गए हैं। इस समय सज्जन पुरुष कष्ट का अनुभव करते हैं और दुष्ट सुखी हैं। इस कलिकाल में जो बुद्धिमान पुरुष धैर्य धारण करता है वही ज्ञानी अथवा पंडित है। अस्मिन् पाठे वयम् पञ्चपञ्चाशत्तमम् षट्पञ्चाशत्तमम् सप्तपञ्चाशत्तमम् अष्टपञ्चाशत्तमम् च श्लोकम् पठितवन्तः। अग्रिमे पाठे एकोनषष्टितमम् षष्टितमम् एकषष्टितमम् द्विषष्टितमम् च श्लोकम्
पठिष्यामः। इयं भगवतः श्रीहरेः वाङ्मयी मूर्तिः, अतः अस्याः पूजा अपि वाङ्मयी एव भवेत् इति हेतोः अयम् उपक्रमः संकल्पितः वर्तते। भगवतः अस्यां वाङ्मयपूजायां सर्वेपि हरिभक्ताः संलग्नाः भवेयुः। शान्तिमन्त्रं वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।